नमस्सकीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रतसभां मे गोपाय चेतसस्याः सभासदः तानिन्द्रियावदक्कुरु सर्वमानिरुपासदा सर्वेभ्यः श्रीवैष्णवेभ्यो नमः भागवतेभ्यो नमस्तमस्तमहादेभ्यो नमः अदेगे हे प्रतिगते भवत्पादमूले मया समर्पिता इमां सौवर्णीं दक्षिणा यत्किञ्चित् दक्षिणां यथोक्तदक्षिणामिव स्वीकृत्य अत्रोपविष्टानाम् एतेषां भगवद्भागवताचार्याणां सन्निधौ विज्ञापनं मया क्रियते क्रियमाणं विज्ञापनमवधानेन श्रूयताम् अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमद्विराट्टकोटिब्रह्माण्डनायकस्य अनेकानेक दिव्यावतारस्वरूपस्य अपारकारुण्यकौशील्यवात्सल्यौदार्य ऐश्वर्यसौन्दर्यमोदधे जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमद्विराट्टकोटिब्रह्माण्डनायकस्य श्रीभूनीलासमेत श्रीवेङ्कटेश्वरस्वामिसन्निधौ राजराष्ट्राभिवृद्ध्यर्थम् आलयं दिनदिनाभिवृद्ध्यर्थम् अस्य देवालयस्य द्वितीयभागनिर्माणप्रारम्भकाले सकलकार्यदिग्विजयानुकूल्यता सिद्ध्यर्थम् श्रीमहालक्ष्मीदेवतानुग्रहकृपाकटाक्षसिद्ध्यर्थम् सर्वसम्पत्समृद्ध्यर्थम् विशेषतः पञ्चमीतीर्थमहोत्सवसन्दर्भे श्रीमहालक्ष्म्याः ध्यानावाहनादिषोडशोपचारपूजान् कर्तुं योग्यता सिद्धिरस्मित्यनुगृह्णन्तु भवन्तः।